श्रीमात्रे नमः। हन्ताख्यामत्कं कबलयति हा हन्त हरिणी हठात् संविद्रूपं हरमहिषि सस्याङ्कुरमसौ कटाक्षव्याक्षेप प्रकटहरिपाषाणपटलैः इमामुच्चेरुच्चाटय झटिति कामाक्षि कृपया। बुधे वा मूके वा तव पतति यस्मिन् क्षणमसौ कटाक्ष कामाक्षि प्रकजडिमशोदपटिमा कथं कारं नास्मै करमुकुलचूडालमुकुटाः नमो वाकं ब्रूयुर्नमुचि परिपन्थि प्रभृतयः। प्रतीचीं पश्यामः प्रकटरुचिनीवारकमनिः प्रभासध्रीचीनां प्रदलितषडाधारकमलां चरन्तीं सौषुम्ने पथि परपदेन्दुप्रविगलत् सुधार्द्रां कामाक्षीं परिणतपरञ्ज्योतिरुदयाम्। कामाक्षी कञ्चदलायदाक्षी।